इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्य वार्ताः। भाजपेति दलस्य द्विचत्वारिंशत्तमे स्थापना दिवसे दलकार्यकर्तृन् सम्बोधयन् श्रीनरेन्द्रमोदी उक्तवान् यत् अस्मत्प्रशासनस्य कार्यनिष्पादने राष्ट्रहितं सर्वोपरि भवति। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्य लोकसभायाम् उक्तवान् यत् भारतदेशः यूक्रेनदेशे संकटात् पूर्वस्मादेव कालात् चिकित्साशास्त्रे अध्ययनशीलानां छात्राणां पाठ्यक्रमपूर्तये अन्यदेशैः सह निरन्तरतया सम्पर्के अस्ति। जम्मूकश्मीरे पुलवामा जनपदस्य त्रालक्षेत्रे अद्य प्रातः सुरक्षाबलैः सह संघर्षे द्वौ आततायिनौ निहतौ। अन्ताराष्ट्रिय मुद्राकोषः कोविडकाले प्रधानमन्त्री गरीब कल्याण अन्न योजना इति कार्यक्रमस्य भूरिशः प्रशंसां कुर्वन् उक्तवान् यत् अनेन निर्धनतायाः वृद्धिः अवरोधिता। अपि च वैद्युतिकी अथ सूचना प्रौद्योगिकी राज्यमन्त्री राजीव चन्द्रशेखरः उक्तवान् यत् प्रशासनं देशे जनेभ्यः उन्मुक्ततया सुरक्षितरूपेण विश्वसनीयतया च उत्तरदायी अन्तर्जालीय व्यवस्थादानाय प्रतिबद्धम् अस्ति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। भाजपेति दलस्य द्विचत्वारिंशत्तमे स्थापनादिवसे दलकार्यकर्तृन् सम्बोधयन् श्रीनरेन्द्रमोदी उक्तवान् यत् अस्मत्प्रशासनस्य कार्यनिष्पादने राष्ट्रहितं सर्वोपरि अस्ति। सः उक्तवान् यत् सम्प्रति प्रशासनं न केवलं लक्ष्यं निर्धारयति परं लक्ष्यं प्राप्नोति अपि। राष्ट्रेण सम्प्रति सार्वकालिकम् उन्नततमं 400 बिलियन डॉलरात्मकं निर्यातलक्ष्यं प्राप्तम्। प्रधानमन्त्रिणा भाजपादलस्य कार्यकर्तारः सूचिताः यत् द्विगुणितशक्तियुतं भाजपा प्रशासनं चतुर्षु राज्येषु प्रत्यावर्तितम्। भारतीय जनता पार्टीति दलेन त्रिषु दशकेषु शतसंख्याकाः राज्यसभासदस्याः योजिताः इत्यपि प्रधानमन्त्रिणा उक्तम्। अवसरेऽस्मिन् दलाध्यक्षः जयप्रकाश नड्डाः दलमुख्यालये दलपताकाम् उत्तोलितवान्। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अद्य लोकसभायाम् उक्तवान् यत् भारतदेशः यूक्रेनदेशे संकटात् पूर्वस्मादेव कालात् चिकित्साशास्त्रे अध्ययनशीलानां छात्राणां पाठ्यक्रमपूर्तये अन्यदेशैः सह निरन्तरतया सम्पर्के अस्ति। यूक्रेनदेशम् आलक्ष्य कृतस्य प्रश्नस्य उत्तरे श्रीजयशंकरः उक्तवान् यत् हंगरीति देशेन छात्राणां पाठ्यक्रमपूरणार्थं प्रस्तावः दत्तः अस्ति। विदेशमन्त्रालयश्च पोलैण्ड, रोमानिया, चेक गणराज्यम्, कजाकिस्तान देशैश्च सह सम्पर्के अस्ति। जम्मूकश्मीरे पुलवामा जनपदस्य त्रालक्षेत्रे अद्य प्रातः सुरक्षाबलैः सह संघर्षे द्वौ आततायिनौ निहतौ। आरक्षिबलेन उक्तं यत् एतौ क्रूरकर्माणौ अंसार गजवात हिन्द अथ च लश्करे तैयब्बा इत्येताभ्याम् आतंकिसंघाभ्याम् सम्बद्धौ आस्ताम्। एतौ आततायिनौ श्रीनगरस्य वहिस्तनक्षेत्रस्य खानमोहग्रामप्रमुखस्य हत्यायाम् अपि संलग्नौ आस्ताम्। अन्ताराष्ट्रिय मुद्राकोषः कोविडकाले प्रधानमन्त्री गरीब कल्याण अन्न योजना इति कार्यक्रमस्य भूरिशः प्रशंसां कुर्वन् उक्तवान् यत् अनेन निर्धनतायाः वृद्धिः अवरोधिता। कोषेन एकस्मिन् प्रतिवेदने उक्तं यत् खाद्यवस्तूनां वितरणं सब्सिडीति अर्थानुदानाभ्यां च निर्धनतायाः उन्मूलने सहायता कृता। अन्यथा अस्मिन् कोरोनाकाले निर्धनतायाः परिमापः 1.05% यावद् वर्धितुम् अशक्नोत्। कोषेन
प्रतिवेदने एतदपि उक्तमस्ति यत् चतुर्दशोत्तर द्विसहस्रतम वर्षतः नवदशोत्तर द्विसहस्रतम वर्षं यावत् भारतदेशे निर्धनतायां तीव्रतया अपचितिः परिलक्षिता अस्ति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रव्यापिनः कोविड्रोधी सूच्यौषधप्रदानाभियानस्य अन्तर्गतम् अधुनावधि प्रायः 85 कोट्युत्तराब्जसंख्याकाः लाभार्थिनः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयेन सूचितं यत् गते अहोरात्रे प्रायः 59,000+15,000 जनाः इदं सूच्यौषधम् आप्तवन्तः। समानावधौ एव देशे 86,000+ नूतनानि कोरोना प्रकरणानि समक्षम् आयातानि। सम्प्रति स्वस्थतामितिः 98.76 मिता वर्तते। गतासु 24 होरासु 98,100+ जनाः कोरोनातः मुक्ताः अभवन्। वैद्युतिकी अथ सूचना प्रौद्योगिकी राज्यमन्त्री राजीव चन्द्रशेखरः उक्तवान् यत् प्रशासनं देशे जनेभ्यः उन्मुक्ततया सुरक्षितरूपेण विश्वसनीयतया च उत्तरदायी अन्तर्जालीय व्यवस्थादानाय प्रतिबद्धम् अस्ति। लोकसभायाम् एकस्य प्रश्नस्य लिखितोत्तरे श्रीचन्द्रशेखरः उक्तवान् यत् भारतीय संगणक आपत्कालिक कार्यनिष्पादनदलम् इत्युक्ते CERT इति देशे आन्तर्जालिक सुरक्षा सम्बन्धितानां घटनानां पर्यवेक्षणं करोति। राष्ट्रपतिः रामनाथकोविन्दः अद्य हॉलैंड देशीय संसदि तद्देशीय प्रधानमन्त्रिणा मार्क रूटेन सह मेलनम् अकरोत्। अत्र अवसरे उभयोः सदनयोः अध्यक्षौ समेत्य अनेके सदनसदस्याः उपस्थिताः आसन्। राष्ट्रपतिः अनन्तरं तत्रत्यं भारतीय समुदायम् अपि मेलिष्यति। ततः अद्य सायं स्वतन्त्रतायाः अमृत महोत्सवस्य अन्तर्गतं श्रीकोविन्दः एकस्मिन् सांस्कृतिक कार्यक्रमे अपि उपस्थितः भविष्यति। कलाक्षेत्र संस्थया आयोजिते अस्मिन् कार्यक्रमे अभिनेतृभिः रामायणस्य कतिपयानाम् अंशानां मञ्चनं विधास्यन्ते। अथ क्रीडावार्तासु IPL क्रिकेट स्पर्धा मालिकायाम् अद्य पुणे नगर्यां महाराष्ट्र क्रिकेट एसोसिएशन क्रीडांगणे कोलकाता नाइट राइडर्स दलं मुंबई इंडियंस दलेन स्पर्धते। तत्रान्तरे ह्यः रॉयल चैलेंजर्स बेंगलुरु दलेन राजस्थान रॉयल्स वृन्दं चतुर्भिः क्रीडकैः पराजितम्। भारतीया बैडमिंटन तारका PB सिन्धुः कोरिया ओपन बैडमिंटन नायक स्पर्धा मालिकायाः महिलैकल वर्गस्य द्वितीयं चक्रं प्राविशत्। दक्षिण कोरियायाः सनद्दियनस्थे क्रीडांगणे संप्रवृत्ते द्वन्द्वे अद्य सिन्धुः अमेरिकायाः लॉरेन लैमम पराजितवती। अपरतः पुरुषैकल वर्गे किदाम्बी श्रीकान्तः अपि प्राग्पान्त्यचक्रं संप्रविष्टः। तेन मलेशियायाः डॉरन ल्यू पराजितः। साम्प्रतं सिन्धुः जापान देशीयां आया अहोरीं, श्रीकान्तश्च इज़राइल देशीयं मिश्रा जिल्बरमैनं सम्मुखीकरिष्यतः। श्रीलंकायां मुख्यः शासकीय सचेतकः जॉनसन फर्नांडो अद्य संसदं सूचितवान् यत् राष्ट्रपतिः गोताबाया राजपक्षे कस्यांचिदपि परिस्थितौ पदत्यागं न करिष्यति। अर्थसंकटाकुले श्रीलंकादेशे जनताभिः राजनीतिकविरोधिभिश्च राष्ट्रपतेः पदत्यागाय अभ्यर्थितम् आसीत्। ध्यानास्पदमस्ति यत् श्रीलंकायां भोजन वाति विद्युद आदीनाम् आपूर्तौ अनियमिततां अभिलक्ष्य जनताभिः विरोध प्रदर्शनं क्रियते। प्रदर्शनानि अभिलक्ष्य सर्वैः केन्द्रीयमन्त्रिभिः अनेकैः सांसदैश्च पदत्यागः कृतः अस्ति। प्रियाः श्रोतारः, मुख्यवार्ताः पुनरेकवारम्। भाजपेति दलस्य द्विचत्वारिंशत्तमे स्थापना दिवसे दलकार्यकर्तृन् सम्बोधयन् श्रीनरेन्द्रमोदी उक्तवान् यत् अस्मत्प्रशासनं कार्यनिष्पादने राष्ट्रहितं सर्वोपरि स्थापयति।